श्रीमहालक्ष्मी नमः। ॐ नमो भगवते वासुदेवाय। शान्ताकारं जगन्नाथं पद्मनाभं सनातनं श्रीवत्साङ्कं हृषिकेशं वन्दे विष्णुं जनार्दनम्। पद्मालया पद्मकरां पद्मगन्धां मनोहरां सर्वसम्पत्प्रदां देवी वन्दे श्रीं कमलालयां। श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहम् सर्वमङ्गलदायकम्। श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परम् शरणागतदीनार्त परित्राणपरायणम्। श्रीमान्नारायणो देवः श्रीश्च तस्य महेश्वरी उभाभ्यां जगदाधारं विश्वरूपं विराजते। लक्ष्मीर्नारायणश्चैव द्वैताद्वैतस्वरूपिणौ भक्तानां हृदि संस्थाप्य मङ्गलस्य प्रदायकौ। यत्र श्रीस्तत्र सौभाग्यं यत्र नारायणो हरिः तत्र धर्मश्च यज्ञश्च तत्र शान्तिः सनातनी। करुणासिन्धुं देवेशं भक्तवत्सलमव्ययम् अनन्तगुणसम्पन्नं नारायणमुपास्महे। दयामयी महालक्ष्मी सर्वलोकैकमातरम् अनाथनाथां शरण्यां तां प्रणमामि पुनः पुनः। दुःखदारिद्र्यशमनं पापतापविनाशनं श्रीलक्ष्मीनारायणस्य स्मरणं परमौषधम्। श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहम् सर्वमङ्गलदायकम्। श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परं शरणागतदीनार्त परित्राणपरायणम्। शङ्खनादेन दिव्येन चक्रज्वाला विराजितं गदापद्मधरं देवं प्रणमामि रमापतिं। मन्दस्मितमुखी देवीं चन्द्रकोटिसमप्रभां रत्नभूषणसम्पन्नां वन्दे श्रीशुभलक्षणाम्। भक्तहृद्गतसन्तापं हरता करुणामयी शरणागतसौभाग्यं ददातु कमलालया। ऐश्वर्यं च यशः सौख्यं धैर्यं धृतिरनुत्तमा विद्या बुद्धिश्च मेधा च त्वत्प्रसादात् प्रवर्धता। धर्मार्थकाममोक्षाण साधनं भवतु प्रभो श्रीसमेत जगन्नाथ प्रसादं कुरु मे प्रभो। गृहेषु मङ्गलं नित्यं हृदये भक्तिरस्तु नः वचने सत्यता नित्यं कर्मणि शुद्धिरस्तु नः। पद्मनाभ जगन्नाथ लक्ष्मीः गयमन्दिर अज्ञानतिमिरध्वंसिं ज्ञानदीपं प्रदीपय। मोहान्धकारनाशाय विवेकं देहि मे प्रभो भक्तिं देहि महालक्ष्मी चरणाम्बुजसेवने। न मे कामो न
मङ्गलं श्रीनिवासस्य मङ्गलं कमलालयाः मङ्गलं जगतान्नाथ मङ्गलं भक्तवत्सल श्रीलक्ष्मीनारायणाभ्यां नमः श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीं ह्रीं क्लीं नमो नारायणाय। ॐ श्री महालक्ष्मे नमः। ॐ नमो भगवते वासुदेवाय। शान्ताकारं जगन्नाथं पद्मनाभं सनातनम् श्रीवत्साङ्कं हृषिकेशं वन्दे विष्णुं जनार्दनम्। पद्मालया पद्मकरां पद्मगन्धां मनोहरां सर्वसम्पत्प्रदां देवी वन्दे श्रीं कमलालयां। श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहं सर्वमङ्गलदायकम्। श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परं शरणागतदीनार्त परित्राणपरायणम्। श्रीमान् नारायणो देवः श्रीश्च तस्य महेश्वरी उभाभ्यां जगदाधारं विश्वरूपं विराजते। लक्ष्मीर्नारायणश्चैव द्वैताद्वैतस्वरूपिणौ भक्तानां हृदि संस्थाप्य मङ्गलस्य प्रदायकौ। यत्र श्रीस्तत्र सौभाग्यं यत्र नारायणो हरिः तत्र धर्मश्च यज्ञश्च तत्र शान्तिः सनातनी। करुणासिन्धुं देवेशं भक्तवत्सलमव्ययम् अनन्तगुणसम्पन्नं नारायणमुपास्महे। दयामयी महालक्ष्मी सर्वलोकैकमातरम् अनाथनाथां शरण्यां तां प्रणमामि पुनः पुनः। दुःखदारिद्र्यशमनं पापतापविनाशनं श्रीलक्ष्मीनारायणस्य स्मरणं परमौषधम्। श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहं सर्वमङ्गलदायकम्। श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परं शरणागतदीनार्त परित्राणपरायणम्। शङ्खनादेन दिव्येन चक्रज्वाला विराजितं गदापद्मधरं देवं प्रणमामि रमापतिं। मन्दस्मितमुखी देवी चन्द्रकोटिसमप्रभां रत्नभूषणसम्पन्ना वन्दे श्रीशुभलक्षणाम्। भक्तहृद्गतसन्तापं हरता करुणामयी शरणागतसौभाग्यं ददातु कमलालया। ऐश्वर्यं च यशः सौख्यं धैर्यं धृतिरनुत्तमा विद्या बुद्धिश्च मेधा च त्वत्प्रसादात् प्रवर्धता। धर्मार्थ
शान्तिं देहि महालक्ष्मी चरणाम्बुजसेवने। न मे कामो न मे लोभो न मे मानो न मत्सरः भवेत् केवल भक्तिर्मे श्रीलक्ष्मीनारा। मङ्गलं श्रीनिवासस्य मङ्गलं कमलालयाः मङ्गलं जगतान्नाथ मङ्गलं भक्तवत्सल। श्रीलक्ष्मीनारायणाभ्यां नमः श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीं ह्रीं क्लीं नमो नारायणाय। ॐ श्री महालक्ष्मे नमः। ॐ नमो भगवते वासुदेवाय। शान्ताकारं जगन्नाथं पद्मनाभं सनातनम् श्रीवत्साङ्कं हृषिकेशं वन्दे विष्णुं जनार्दनम्। पद्मालया पद्मकरां पद्मगन्धां मनोहरां सर्वसम्पत्प्रदां देवी वन्दे श्रीं कमलालयां। श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहम् सर्वमङ्गलदायकम्। श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परम् शरणागतदीनार्त परित्राणपरायणम्। श्रीमान्नारायणो देवः श्रीश्च तस्य महेश्वरी उभाभ्यां जगदाधारं विश्वरूपं विराजते। लक्ष्मीर्नारायणश्चैव द्वैताद्वैतस्वरूपिणौ भक्तानां हृदि संस्थाप्य मङ्गलस्य प्रदायकौ। यत्र श्रीस्तत्र सौभाग्यं यत्र नारायणो हरिः तत्र धर्मश्च यज्ञश्च तत्र शान्तिः सनातनी। करुणासिन्धुं देवेशं भक्तवत्सलमव्ययम् अनन्तगुणसम्पन्नं नारायणमुपास्महे। दयामयी महालक्ष्मी सर्वलोकैकमातरम् अनाथनाथां शरण्यां तां प्रणमामि पुनः पुनः। दुःखदारिद्र्यशमनं पापतापविनाशनम् श्रीलक्ष्मीनारायणस्य स्मरणं परमौषधम्। श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहम् सर्वमङ्गलदायकम्। श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परं शरणागतदीनार्त परित्राणपरायणम्। शङ्खनादेन दिव्येन चक्रज्वाला विराजितं गदापद्मधरं देवं प्रणमामि रमापतिं। मन्दस्मितमुखी देवीं चन्द्रकोटिसमप्रभां रत्नभूषणसम्पन्नां वन्दे श्रीशुभलक्षणाम्। भक्तहृद्गतसन्तापं हरता करुणामयी शरणागतसौभाग्यं ददातु कमलालया। ऐश्वर्यं च यशः सौख्यं धैर्यं धृतिरनुत्तमा विद्या बुद्धिश्च मेधा च त्वत्प्रसादात् प्रवर्धता।
महालक्ष्मी चरणाम्बुजसेवने न मे कामो न मे लोभो न मे मानो न मत्सरः भवेत् केवल भक्तिर्मे श्रीलक्ष्मीनारा मङ्गलं श्रीनिवासस्य मङ्गलं कमलालयाः मङ्गलं जगतान्नाथ मङ्गलं भक्तवत्सल श्रीलक्ष्मीनारायणाभ्यां नमः श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीं ह्रीं क्लीं नमो नारायणाय। ॐ श्री महालक्ष्मे नमः। ॐ नमो भगवते वासुदेवाय। शान्ताकारं जगन्नाथं पद्मनाभं सनातनं श्रीवत्साङ्कं हृषिकेशं वन्दे विष्णुं जनार्दनम् पद्मालया पद्मकरां पद्मगन्धां मनोहरां सर्वसम्पत्प्रदां देवी वन्दे श्रीं कमलालयां श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहं सर्वमङ्गलदायकम् श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परं शरणागतदीनार्त परित्राणपरायणम् श्रीमान् नारायणो देवः श्रीश्च तस्य महेश्वरी उभाभ्यां जगदाधारं विश्वरूपं विराजते लक्ष्मीर्नारायणश्चैव द्वैताद्वैतस्वरूपिणौ भक्तानां हृदि संस्थाप्य मङ्गलस्य प्रदायकौ यत्र श्रीस्तत्र सौभाग्यं यत्र नारायणो हरिः तत्र धर्मश्च यज्ञश्च तत्र शान्तिः सनातनी करुणासिन्धुं देवेशं भक्तवत्सलमव्ययम् अनन्तगुणसम्पन्नं नारायणमुपास्महे दयामयी महालक्ष्मी सर्वलोकैकमातरम् अनाथनाथां शरण्यां तां प्रणमामि पुनः पुनः दुःखदारिद्र्यशमनं पापतापविनाशनं श्रीलक्ष्मीनारायणस्य स्मरणं परमौषधम् श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहं सर्वमङ्गलदायकम् श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परं शरणागतदीनार्त परित्राणपरायणम् शङ्खनादेन दिव्येन चक्रज्वाला विराजितं गदापद्मधरं देवं प्रणमामि रमापतिं मन्दस्मितमुखी देवी चन्द्रकोटिसमप्रभां रत्नभूषणसम्पन्ना वन्दे श्रीशुभलक्षणाम् भक्तहृद्गतसन्तापं हरता करुणामयी शरणागतसौभाग्यं ददातु कमलालया ऐश्वर्यं च यशः सौख्यं धैर्यं धृतिरनुत्तमा विद्या बुद्धिश्च मेधा च त्वत्प्रसादात् प्रवर्धता
महालक्ष्मी चरणाम्बुजसेवने न मे कामो न मे लोभो न मे मानो न मत्सरः भवेत् केवल भक्तिर्मे श्रीलक्ष्मीनारा मङ्गलं श्रीनिवासस्य मङ्गलं कमलालयाः मङ्गलं जगतान्नाथ मङ्गलं भक्तवत्सल श्रीलक्ष्मीनारायणाभ्यां नमः श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीं ह्रीं क्लीं नमो नारायणाय ॐ श्री महालक्ष्मे नमः ॐ नमो भगवते वासुदेवाय शान्ताकारं जगन्नाथं पद्मनाभं सनातनम् श्रीवत्साङ्कं हृषिकेशं वन्दे विष्णुं जनार्दनम् पद्मालया पद्मकरां पद्मगन्धां मनोहरां सर्वसम्पत्प्रदां देवी वन्दे श्रीं कमलालयां श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहं सर्वमङ्गलदायकम् श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परं शरणागतदीनार्त परित्राणपरायणम् श्रीमान् नारायणो देवः श्रीश्च तस्य महेश्वरी उभाभ्यां जगदाधारं विश्वरूपं विराजते लक्ष्मीर्नारायणश्चैव द्वैताद्वैतस्वरूपिणौ भक्तानां हृदि संस्थाप्य मङ्गलस्य प्रदायकौ यत्र श्रीस्तत्र सौभाग्यं यत्र नारायणो हरिः तत्र धर्मश्च यज्ञश्च तत्र शान्तिः सनातनी करुणासिन्धुं देवेशं भक्तवत्सलमव्ययम् अनन्तगुणसम्पन्नं नारायणमुपास्महे दयामयी महालक्ष्मी सर्वलोकैकमातरम् अनाथनाथां शरण्यां तां प्रणमामि पुनः पुनः दुःखदारिद्र्यशमनं पापतापविनाशनं श्रीलक्ष्मीनारायणस्य स्मरणं परमौषधम् श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहं सर्वमङ्गलदायकम् श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परं शरणागतदीनार्त परित्राणपरायणम् शङ्खनादेन दिव्येन चक्रज्वाला विराजितं गदापद्मधरं देवं प्रणमामि रमापतिं मन्दस्मितमुखी देवीं चन्द्रकोटिसमप्रभां रत्नभूषणसम्पन्ना वन्दे श्रीशुभलक्षणाम् भक्तहृद्गतसन्तापं हरता करुणामयी शरणागतसौभाग्यं ददातु कमलालया ऐश्वर्यं च यशः सौख्यं धैर्यं धृतिरनुत्तमा विद्या बुद्धिश्च मेधा च त्वत्प्रसादात् प्रवर्धता
भक्तिं देहि महालक्ष्मी चरणाम्बुजसेवने। न मे कामो न मे लोभो न मे मानो न मत्सरः भवेत् केवल भक्तिर्मे श्रीलक्ष्मीनारा। मङ्गलं श्रीनिवासस्य मङ्गलं कमलालयाः मङ्गलं जगतान्नाथ मङ्गलं भक्तवत्सल। श्रीलक्ष्मीनारायणाभ्यां नमः श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीं ह्रीं क्लीं नमो नारायणाय। ॐ श्री महालक्ष्मे नमः। ॐ नमो भगवते वासुदेवाय। शान्ताकारं जगन्नाथं पद्मनाभं सनातनं श्रीवत्साङ्कं हृषिकेशं वन्दे विष्णुं जनार्दनम्। पद्मालया पद्मकरां पद्मगन्धां मनोहरां सर्वसम्पत्प्रदां देवी वन्दे श्रीं कमलालयां। श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहं सर्वमङ्गलदायकम्। श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परं शरणागतदीनार्त परित्राणपरायणम्। श्रीमान् नारायणो देवः श्रीश्च तस्य महेश्वरी उभाभ्यां जगदाधारं विश्वरूपं विराजते। लक्ष्मीर्नारायणश्चैव द्वैताद्वैतस्वरूपिणौ भक्तानां हृदि संस्थाप्य मङ्गलस्य प्रदायकौ। यत्र श्रीस्तत्र सौभाग्यं यत्र नारायणो हरिः तत्र धर्मश्च यज्ञश्च तत्र शान्तिः सनातनी। करुणासिन्धुं देवेशं भक्तवत्सलमव्ययम् अनन्तगुणसम्पन्नं नारायणमुपास्महे। दयामयी महालक्ष्मी सर्वलोकैकमातरम् अनाथनाथां शरण्यां तां प्रणमामि पुनः पुनः। दुःखदारिद्र्यशमनं पापतापविनाशनं श्रीलक्ष्मीनारायणस्य स्मरणं परमौषधम्। श्रीलक्ष्मीनारायणं वन्दे भक्ताभीष्टप्रदायकम् करुणामृतसन्दोहं सर्वमङ्गलदायकम्। श्रीलक्ष्मीनारायणं वन्दे जगत्पालनतत्परं शरणागतदीनार्त परित्राणपरायणम्। शङ्खनादेन दिव्येन चक्रज्वाला विराजितं गदापद्मधरं देवं प्रणमामि रमापतिं। मन्दस्मितमुखी देवीं चन्द्रकोटिसमप्रभां रत्नभूषणसम्पन्नां वन्दे श्रीशुभलक्षणाम्। भक्तहृद्गतसन्तापं हरता करुणामयी शरणागतसौभाग्यं ददातु कमलालया। ऐश्वर्यं च यशः सौख्यं धैर्यं धृतिरनुत्तमा विद्या बुद्धिश्च मेधा च त्वत्प्रसादात् प्रवर्धते।
भक्तिं देहि महालक्ष्मी चरणाम्बुजसेवने। न मे कामो न मे लोभो न मे मानो न मत्सरः भवेत् केवल भक्तिर्मे श्रीलक्ष्मीनारायणे।